श्रीमद्भगवद्गीते अध षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगः। श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आजपम् अहिंसा सत्यमक्रोधस्त्यागशान्तिरवैषुणं दया भूतेष्वलोलुप्तं मार्तवं क्रीरचाबलं देचक्षमादृते शौचम् अत्रोगो नादिमानिधा भवन्ति सम्पदं दैवी ममिजातस्य भारत दम्भोदर्भोऽभिमानश्च क्रोधपारुष्यमेव च अज्ञानं चापि जातस्य पार्थसम्पदमासुरी दैवी सम्पद्विमोक्षाय निबन्धायासुरिमता मासु च सम्पदं दैवीम् अभिजातोषि पाण्डव तौ भूतसर्गौ लोकेऽस्मिन् दैव आशुर एव च दैवो विस्तर च प्रोक्त आशुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनाना विदुरासुराः न शौचं नाभिचाचारो न सत्यं देशो विद्यते असत्यम् अप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत्कामहैतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहात् गृहीत्वा षट्ग्राहान् प्रवर्धन्ते शुचिव्रताः चिन्तामपरिमेयां च प्रलयान्धामुपाश्रिताः कामो बभूकपरमा एतावदिति निश्चिताः आशापाश च दैर्बद्धा कामक्रोधपरायणाः ईगन्धे कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमत्यमया लब्धमिमं प्राप्स्येयमनोरथम् इदमस्तीतम् अभीमे भविष्यति पुनर्तनम् असौ मया हतश्चत्रुर्गनिष्ये चाभरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आद्योऽभिजनवानस्मि कोऽन्योऽस्ति शत्रुषो मया यक्षे दास्यामि बोधिष्य इत्थयज्ञानविमोहिताः अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भावितास्तप्ता धनमानमदान्विताः यजन्ते नाम यज्ञस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्भं कामं क्रोधं संश्रिताः मामात्मपरदेहेषु प्रत्विषन्तोऽप्यसूयकाः तानकं दिशतः क्रूरान् संसारेषु नराधमान् क्षिपां यजस्रपशुभा नासुरेष्वेव योनिषु आशुरं योनिमाभन्ना मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्त्यदमां गतिं त्रिविधं नरकस्येदं द्वारं नाचनमात्मनः कामक्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तकौन्तेय तमोद्वारैस्त्रिभिर्नरक आचरत् आत्मनः श्रेयस्ततो याति परां गतिम् यः सहस्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिं तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।